श्रीः श्रीमदे रामानुजाय नमः श्रीमदे निगमान्तमहादेशिकाय नमः श्रीसूक्तं श्रीरङ्गरामानुजमहादेशिकाय नमः हिरण्यवर्णां हरिणीं स्वर्णरजतस्रजां हिरण्यवर्णां हरिणीं स्वर्णरजतस्रजां चां गिरण्मयीं लक्ष्मीं जातवेतो म आवघ तां म आवह जातवेदो लक्ष्मीमनपकामिनीं यस्यां हिरण्यं विन्देयं कामस्वं पुरुषानघम् अश्वपूर्वां रदमद्यां हस्तिनादप्रबोधिनीं श्रियं देवी मुभये श्रीर्मादेवी जुषतां कां सुस्मितां हिरण्यप्राकारा मात्रां ज्वलन्तीं तृप्तां दर्पयन्तीं बद्मे स्थितां बद्मवर्णाम् स्वामि हो भगवये श्रियं चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां बत्मनेमीं। चरणमघं प्रभत्ये लक्ष्मीर्मे नस्यतां त्वां वरुणे आदित्यवर्णेदभसोदि जातो वनस्पतिस्तव वृक्षोदबिल्ब्वघा तस्य पलानि तपसानुदन्धु मायान्तराया च बाह्या अलक्ष्मीः उभै तु मां प्रातुर्बुदोऽस्मि राष्ट्रेस्मिन् कीर्तिं मृत्तिं ददातु मे श्रुविपाशामलां ज्येष्ठामलक्ष्मीर्नासाम्यघम् अबुधिमसंवृत्तिं च सर्वां निर्नोदमे गृहात् न्दत्वारां दुरादर्शां नित्यपुष्टां करिषिणीं ईश्वरीकं सर्वभूतानां तामिहो भगवये श्रियम् <laughs> मनस काममागूधिं वासः पशूनां रूपमन्नस्य मयि श्रीश्रयतां यसगा कर्तमेन प्रजाभूता मयि सम्भवगत्तमं श्रियं वासय मे कुले मातरं बद्ममालिनी हा भसृजन्धु स्निग्धानि च गृहे निचदेवी मादरं श्रियं वासय मे कुले आर्त्रां पुष्करिणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेतोम आवह आर्त्रां यकरिणीं यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं आवह तां म आवह जातवेदो जातवे लक्ष्मीमनपकामिनीं यस्यां हिरण्यं प्रपूतं कावो दास्योऽस्मान् विन्तेयं पुरुषानघम् बत्मप्रिये बत्मिनी बत्मघस्ते, बत्मालये बत्मदलाय दाक्षी विश्वप्रिये विष्णुमनोनुकूले वद्पादपद्मं मयि सन्निधत्स्व श्रियै जदश्रिय आणिर्याय श्रियं वयो जनितृप्यो ददातु श्रियं वसाना अमृतत्वमायन् भवन्ति सत्यसमिता निदत्योन् श्रियये वैनं तत् श्रिया सन्दं मृजा वषट्कृत्यं सन्तत्तं सन्दीयते प्रजया पशुभिः य एवं वेद ॐ महादेव्यै च विद्महे विष्णुपत्तिन्यै च धीमही तन्नो लक्ष्मीप्रचोदयात् इति श्रीसुक्तं समाप्तम् सर्वं श्रीकृष्णार्पणमस्तु अडीन् रामानुजदासन् लोका समस्ता सुखिनो भवन्तु सर्वे जना सुखिनो भवन्तु